प्रणम्य सिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे निच्चं मायुष्कामार्धसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्दकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव सप्तमं विघ्नराजं च धूम्नवर्णं तदाष्टकं नवमं बालचन्द्रं च तु विनायकम् एकादशं गणपतिं तु गजाननं द्वादशैतानि नामानि त्रिसंज्ञम्यप्पटेन्नर न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यां धनार्थी लभते धनम् पुत्रार्दि लभते पुत्रान् मोक्षार्दि लभते गतिम् जपेत् गणपति स्तोत्रम् षड्भिर् मासै फलम् लभेत् संवत्सरे क सिद्धिं च लभते नात्र संशयः अष्टानां ब्रह्मणानां च लिखित्वा समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः